ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतु आनुशृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती दीनामित्रियवतु ॐ गणेशाय नमः। ॐ सरस्वत्यै नमः। ॐ गुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यात इषुः शिवतमा शिवं बभूवते तनुः शिवासरव्याय तवतया नो रुद्रमृडया याते रुद्र शिवा तनूरघोरा पापकाशिनी तया नस्तनुवास्यन्तमया गिरिशन्ताभिचाकशीः यानिशं गिरिशन्त हस्ते विवर्षस्तवे शिवां गिरित्रतां कुरु माहि पुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिसच्चावदामसि यदा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोदधि वक्ता प्रथमो दैव्योऽभिषक् आहि गच्छ सर्वान् जम्बयन् सर्वाच्च यातु धन्यः असौ यस्ताम्रो अरुणभूत बभ्रुः सुमङ्गलः एचेमागुं रुद्रा आदितो दिक्षु श्रिताः सहस्रशो वैशाखुं हेदयीमहे असव्यो वसर्पति नीलग्रीवो विलोहिताः उदैनं गोपा अदृशन्नदृशन्नुदहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयाति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोर्जाम् याश्च ते हस्त इषवः पराता भगवो वपा अवतज्य धनुस्वगुं सहस्राक्षसतेषु दे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विद्यं दनः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नः शेषव आहुरस्य निषङ्गतिः याते हेतिर्मीदुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतः स्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायान तताय दृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अधोय इषुदिस्तवारे अस्मिन् निदेहितम् श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशं च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय धीमते पत्रीनां पतये
नमो नमो बब्लुषाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हंचाय वनानां पतये नमो नमो रोहिताय तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्धयते पत्रीणां पतये नमो नमः कृष्णवीताय धावते सत्त्वानां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिन इषुदिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमः सृकादिभ्यो जिगागं सद्भ्यो मुष्णतां पतये नमो नमो सीमभ्यो नक्तं चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरचराय कुलुञ्चानां पतये नमो नमः इषमभ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयुच्चद्भ्यो विसृजद्भ्यश्च वो नमो नमो सद्भ्यो विद्युद्भ्यश्च वो नमो नमः आसेनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः नम आव्यादिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम गुगणाभ्यस्त्रगं हतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रथेभ्यश्च वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्धिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो वीरुष्टमाय शेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आसवे चाधिराय च नमः शीघ्रियाय च शीघ्राय च नम ऊर्ण्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्नियाय च नमः शोभ्याय च प्रतिसर्याय च नमो
याम्याय च क्षेम्याय च नम उर्वर्याय च कल्याय च नम श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नम आशुषेणाय चाशुरताय च नमः सूराय चावविदन्ते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो धुन्दुभ्याय चाहनन्याय च नमो दृष्णवे प्रमुषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तिग्नेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पद्याय च नम काट्याय च नीप्याय च नम सूध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नम गोप्याय चावक्ष्याय च नमो वर्ष्याय चावर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रियाय चाकक्ष्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः सिंहाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीध्याय च कूल्याय च नम पार्याय चावार्याय च नम प्रकरणाय चोत्तरणाय च नम आतार्याय चालाध्याय च नम षष्ट्याय च वेण्याय च नम सिकक्ष्याय च प्रवाह्याय च नम इरिण्याय च प्रपद्याय च नम हिकुंसिलाय च क्षयणाय च नम कपर्दिने च पुलस्तये च नम गोष्ट्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नम काक्ष्याय च गह्वरिष्ठाय च नमो ओ हृदयाय च निवेष्ट्याय च नम पागं सव्याय च रजस्याय च नम शुष्ट्याय च हरित्याय नमो लोप्याय चोलप्याय च नम ऊर्म्याय च शून्याय च नम पन्याय च पर्णसज्जाय च नमो पगुरमाणाय चाविघ्नते च नम आकिदते च प्रकिदते च नमो वकिरिकेभ्यो देवानागुं हृदयेभ्यो नमो वीक्षणकेभ्यो नमः विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम अमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनामाविर्मारोमो येषां किञ्चनाममत् याते रुद्रशिवा तनुः शिवा विश्वासवेशजी शिवा रुद्रस्य वेशजी दयानो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयध्वीराय प्रभरामहे मतिम् यदा न स्यमशद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्कृति क्षयध्वीराय नमसा विधेमते यच्चञ्च योच्च मनुरायजे पिता तदस्याम तव रुद्र प्रणीतौ मानो मान्तमुत मानो अर्भकं मानभुक्षन्तमुत मानभुक्षितम् मानो वदि पितरं मोत मातरं प्रियामानस्तन्वो रुद्ररीरिषः मानस्तोके तनये मान आयुषी मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभावितो वदिर्हविष्मन्तो नमसा विधेमते आरात्ते गोग्न उत पूरुषग्ने क्षयध्वीराय सुं नमस्मेते
अस्तु रक्षा च नो अधि च देव बृह्यदा च नः शर्म यच्च द्विवर्हा आहा स्तुहि श्रुतं गर्त सदं युवानं मृगन्न भीममुपहन्तु मुग्रम् मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निव पन्तु सेना आहा परिणो रुद्रस्य हेतिर्वृणक्तु परिद्वेषस्य दुर्मती लगायोः अवस्थिरामगवद्भ्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडया मीडुष्टम शिवो नः सुमना भव परमे वृक्ष आयुधन्निदाय कृत्तिं वासन आचर पिनाकं बिभ्रदागहि विकिरीत विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मिन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रसु ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्मिन्न महच्चर्णवेऽन्तरिक्षे भव अधि नीलग्रीवाश्चितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रा उपस्थिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानमधिपतयो विशिखासक्कवर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पदां परिरक्षय ऐलभृदाय व्युदः ये तीर्थानि प्रचुरन्ति सृकावन्तो निषङ्गिणः या एतावन्तच्च भूयगुं सच्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् एम् अन्तरिक्षे ये दिवि येषामन्नं वातु वरुषमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशात्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं विष्णो यच्च नो द्वेष्टितं ॐ जम्बे ददामि त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नो यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुस्तिः यशि सुधन्वा यो विश्वस्य क्षयति वेषजस्य यक्ष्वा महेशौ मनसाय रुद्रं नमो वीर्देवमसुरं ध्रुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशजो यगं शिवाभिमस्य नः ये ते सहस्रमयुतं पाशा मृत्योर्मच्चाय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवोऽहम् ॐ शान्ति शान्ति शान्तिः ॐ अज्ञा विष्णो सजोषसे मा वर्धन्तु वाङ्गिरः जुम्नैर्वाजे विरागतम्
वाजश्च मे प्रसवश्च मे प्रयितिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावच्च मे श्रुतिश्च मे ज्योतिश्च मे सुवच्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुच्च मे चित्तं च मारीतं च मे वाक्च मे मनुच्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मभोजश्च मे सहश्च मायुश्च मे जरा च आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठं च मारिवच्चं च मे मन्युच्च मे वामच्च मे मच्च मे वच्च मे जेमा च मे महिमा च मे वरिमा च मे प्रदिमा च मे वस्मा च मे द्रागुया च मे वृद्धं च मे वृद्धिश्च मे तच्चं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषिच्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्य मे सुगं च मे सुभदं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे संच मे मयच्च मे प्रियञ्च मे नुकामच्च मे कामच्च मे सौमनसच्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगच्च मे द्रविणञ्च मे यन्ता च मे दत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सूच्च मे प्रसूच्च मे शीरञ्च मे लयच्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नुमायश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च शयनञ्च मे चूषा च मे सुदिनञ्च मे ऊर्च मे सुनृता च मे पयच्च मे रसच्च मे कृतञ्च मे मधुच मे सघ्रिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे क्षेत्रं च मौद्भित्यं च मे रयच्च मे रायच्च मे पुष्टं च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयच्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे पूयवाच्च मे नञ्च मे क्षुश्च मे व्रीहयाच्च मे यावा आच्च मे माशा आच्च मे तिला आच्च मे मुद्गाश्च मे कल्वा आच्च मे गोधूमा आच्च मे मसुरा आच्च मे प्रियङ्गवच्च मे नवच्च मे श्यामाका आच्च मे नीवारा आच्च मे अस्मा च मे मृत्तिका च मे गिरयच्च मे पर्वताच्च मे सिकताच्च मे वनस्पतयच्च मे हिरण्यञ्च मे यच्च मे सीसञ्च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च म आपच्च मे वीरुदच्च मे औषधयच्च मे कृष्णपच्चं च मे कृष्णपच्चं च मे ग्राम्याच्च मे पसव आरण्याच्च मे यज्ञेन कल्पतां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसुतिश्च मे कर्म च मे शक्तिश्च मे दच्च मयेमच्च मयितिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे दाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देव इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे तरिक्षं च म इन्द्रश्च मे ज्योश्च म इन्द्रश्च मे दिशिश्च म इन्द्रश्च मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसोच्च मे रश्मिच्च मे दाभ्यश्च मे दिपतिश्च म उपागुंसोच्च मेऽन्तर्यामच्च म ऐन्द्रवायवच्च मे मैत्रावरुणच्च म आश्विनच्च मे प्रतिप्रस्थानच्च मे शुक्रच्च मे मन्धी च म आग्रायणच्च मे वैश्वदेवच्च मे ध्रुवच्च मे वैश्वानरच्च म ऋतुग्रहाच्च मे दिग्राह्याच्च म
ऐन्द्राग्नच्च मे वैश्वदेवच्च मे मरुत्वतीयाच्च मे माहेन्द्रच्च आदित्यश्च मे सावित्रच्च मे सारस्वतच्च मे पौष्णच्च मे पात्नीवतच्च मे हरियोजनच्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्णियाच्च मे सृचश्च मे चमसाच्च मे ग्रावणाच्च मे स्वरवच्च मधुपरवच्च मे ऋषवणे च मे द्रोणकलशच्च मे वायुव्यानि च मे पूतभृच्च म आधवनीयच्च मे आग्नीन्द्रं च मे हविर्दानं च मे गृहाच्च मे सदच्च मे पुरोडाशाच्च मे पचताच्च मे ववृदच्च मे स्वगाकाराच्च मे अग्निश्च मे कर्मच्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिचिच्च मे द्यौश्च मे सक्वरीरङ्गुलयो दिशिच्च मे यज्ञेन कल्पतामृक्ष मे सामच मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतुश्च मे व्रतञ्च मे होरात्रयो ओ दृष्ट्या बृहद्रन्तरे च मे यज्ञेन कल्पेताम् गर्भाच्च मे वत्साच्च मे त्रयविच्च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविच्च मे पञ्चावी च मे त्रिवत्सच्च मे त्रिवात्साच्च मे तुर्यवाच्च मे तुर्यौही च मे पष्टवाच्च मे पष्टौही च मवुक्षा च मे वशा च वृषभच्च मे वेहच्च मे नड्वाञ्च मे धेनुच्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपान् यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रच्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रच्च मेष्टा च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे षाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे षट्चत्वारिंशच्च वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवच्च मूर्धा च यस्याच्चाप्यायनच्चाच्च भौवनच्च भुवनच्चाधिपतिश्च ॐ इडा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुग्धामदानि शगंशिषिद्विश्वे देवा सूक्तवाच मृदविमातर्मामाहिगुंसीर्मधुमहिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्याम् मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो वदन्तु ॐ शान्ति शान्ति शान्तिः